नमश्च स्वाध्यायं आज्ञयश्च स्वाध्यायं प्रवचने च अग्निहोत्रं च स्वाध्यायं प्रवचने च मानश्च स्वाध्यायं प्रवचने च मानुषं प्रजा च स्वाध्यायं प्रवचने च प्रजनश्च स्वाध्यायं प्रवचने च प्रजातिश्च स्वाध्यायं प्रवचने च सत्यमिति सत्यमचारीकरः कपरिति कपोर्विक्रम पौरुषुष्टिः स्वाध्याय प्रवचने वेदेति माघो मौद्धल्यः तद्धितमस्तद्धितमः आमृतस्य एव वेत्तिं कृष्णं गिरेयुः ऊर्ध्वपवित्रो वाजिनीवस्मृतमस्मि द्रविणं सदर्शनं सुमेधामृतोऽपितः इधिकृशङ्घोर्वेदानुवचनं वेदमनोभाषाव्यो क्षेमाशिवामृतास्ति सत्यं वदा धर्मञ्चरा स्वाध्यायान्मा प्रमदः आचार्याय प्रियं धर्माहृत्य प्रजातन्तुम् आज्ञगच्छेत्सीः सत्यान्नप्रमथितव्यं धर्मान्नप्रमथितव्यं कुशलान्नप्रमथितव्यं भूत्यैनप्रमथितव्यं स्वा